ராதே கிருஷ்ணா. ஸ்கந்தம் 1 அத்தியாயம் 10. अथ दशमोऽध्यायः. सौनकोवाच हत्वा स्वरिक्तस्पृध आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजै प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किमाकारशीत्तदः. सूदोवाच वंशं कुरोर्वंशदवाग्निर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः. निशम्य भीष्मोक्तमदाच्युदुक्तं प्रवृत्तविज्ञानविदूरविभ्रमः ससासगामिन्द्र इवाजिदाश्रयः परिद्युबान्धाम् अनुजानुवर्तितः. कामं बवर्षपर्जन्यः सर्वकामदुकामही ऋषिचोष्मव्रजान् गावः पयसोदस्वतीर्मुदा नद्यः समुद्रा गिरयः स वनस्पतिभिरुदः फलन्त्योषधयो सर्वां कामं मन्मृदु तस्य वै नादयो व्याधय क्लेशां दैवभूतात्महेतवः. अजातशत्रौ अभवन् जन्तूनां राज्ञि कर्हिचित् उषित्वा हास्तिनपुरे मासान् कतिभयान् हरिः सुहृदां च विशोकाय स्वसुच्च प्रियकाम्यया आमन्त्र्य च अभ्यनुज्ञातः परिष्वज्याभिवाद्यतम् आरुरोगरतं कैचित् परिष्वक्तोऽभिवादितः. सुभद्रा द्रौपदी कुन्ती विराटतनया तदा गान्धारी धृतराष्ट्रच्च युयुत्सुर्गौतमो यमौ मृगोदरच्च दौम्यच्च त्रियो मत्स्यसुधादयः न सेहिरे विमुह्यन्तो विरहं सार्गधन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुं नोत्सहते बुधः. कीर्त्यमानं यशो यस्य सहृदाकर्ण्यरोचनं तस्मिन्यस्तदीयपार्ताः सहेरन् विरहं कदं दर्शनस्पर्शसंलाभ शयनासनभोजनैः सर्वे ते अनिमिषैरक्षैः तमनुद्रुतचेतसः वीक्षन्दस्नेहसम्बद्धा विचैलुस्तत्र तत्रः न्यरुन्दन् उत्कलद्बाष्पम् औद्गण्ड्या देवकी सुते निर्याज्यकारान्नो भद्रम् इति स्यात् बान्धवस्त्रियः मृदङ्गसङ्गभैर्यच्च वीणापणवगोमुखाः दुन्दुर्यानकगण्डात्या नेदुर्दुन्दुभयस्तदा प्रासादशिखरारूढाः कुरु नार्यो दिदृक्षया ववृषु कुसुमै कृष्णं प्रेमव्रीडास्मिते क्षणाः सिदादपत्रं जग्राह मुक्तादाम विभूषितं रत्नदण्डं गुडाकेशः प्रियप्रियतमस्य उद्धवसात्यगिच्चैव व्यजने परमात्मुदे विकीर्यमाणः कुसुमै रेजे मधुमतिपदी असूयन्दाशिषः सत्याः तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसा कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः स वै किलायां पुरुषः पुरातनो य एक आसीदविशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निशि शुद्ध शक्तिशो स एव भूयो निजवीर्यचोदितां सजीवमायां प्रकृतिं सिसृक्षति अनामरूपात्मनि रूपनामनि विदिस्समानो अनुससार शास्त्रकृते स वा अयं यत्पदमत्र सोरयोजितेन्द्रिया निर्जितमातरिश्वनः पश्यन्ति भक्त्युत्कलितामलात्मनां नन्वेषसत्त्वं परिमाष्टुमर्हति स वा अयं सख्यनुगीतसत्कतो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजद्यवद्यत्ति न तत्र सज्जते यदा ह्यधर्मेण दमोदियो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल दत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि ददद्युगे युगे अहो अलं प्लाक्यतमं यदोकुलम् अहो अलं पुण्यतमं मदोर्वनं यदेष पुंसां वृषभश्रियः पतिः स्वजन्मना चङ्क्रमणेन चाञ्जलि अहो बतस्वर्यसस्थिरस्करी कुसत्तली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेषितं स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं मृदस्नानहुदादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति या सख्यतरामृतं मुहुर्वृजस्त्रियः सम्मुहुर्यदाशयाः
या वीर्यशुल्केन हृदा स्वयंवरे प्रमद्य चैत्यप्रमुखान् सुष्मिणः प्रत्युम्न साम्बाम्ब सुधादयो परा याच्चाहृदा भौमवदे सहस्रशः एता परं त्रित्वमवाप्तपेशलं निरस्तशौचं वद साधु कुर्वदे यासां मृगात् पुष्करलोचनपदिः न जात्ववैद्या हृदिभिर्हृदि स्पृशन् एवं विधा गदन्तीनां स गिरः पुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययो हरिः अजातशत्रुपृतनां गोपीताय मधुद्विषग परेभ्य सङ्गीतस्नेहात् प्रायुं तच्च दृङ्गिणीम् अत दूरगतान् सौरिः कौरवान् विरहातुरान् संनिवर्त्य दृढं स्निग्धान् प्रायास्वनगरीं प्रियैः कुरुताङ्गलपाञ्जालान् सूरसेनान् स यामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वदानत मरुदन्वम् अधिक्रम्य सौवीरावीरयोपरान् आनर्तान् भार्गवोपागाद शान्तबाहो मनाग्विभो तत्र तत्रैः हरिप्रत्युद्यतार्हणः सायं वेदे दिशं पश्चात् गविष्ठो गां गतस्तदा श्रीहरये नमः।